दैवासुर संपद भीमगुजनासुररोद्धाय ओम तत्सत् ओम तत्सत् ओम तत्सत्। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता सप्तदशाध्याय श्रद्धात्रय विभगयोग अर्जुन उवाच एतत्र विदमत्सिक्षं ज्ञायन्ते श्रद्धयन्यथा तसन्नस्तातुका कृष्ण सत्त्वमावृतस्तम। श्रीभगवानुवाच त्रिविधा सत्ता दैनन्मा समावजा सत्यैरजुरिचैव सत्तानुर्वस्मर्वस्स श्रद्धा भवते भारत सद्धमयं पुरुष एव च सत्यमेव यक्ष रक्षंसि राजसा भूतगणंश्चैन्ये तमभाजना कोशास्त्रो विहितं घोरं तत्पन्दिते तपोजना दम्भाङ्गरुढं युक्ता कमोरागो वदन्यता कक्षयन्त शरीरस्थं भूतग्रामं अचेतसा मञ्चे वत्सो शरीरस्थं तं विद्यासुरनिश्चयन् अरतवे सर्वस्व त्रिविधो मोदे प्रिया जगतव तदादानं दशन्वेदम् इमं शृणु अयोदत्तबलारुग्धं सुखवृद्धि विवर्धनं दृष्टस्निग्धातिरारुग्धं आनासत्तिकप्रिया तत्त्वं लवणात् तृष्ण तीक्ष्णवृक्षविदायिनं हररजसस्ता दुःखसुखामयं हृदा अनामङ्गलो रसं उतीवृतं जगत् सुचेष्टमपि चामेद्धं भुजनं तमसो प्रियम् ओदाकांक्षी विरिजक्क विनिदिष्ट ज इज्जते दुष्टमतिमानं समलयतो सत्तिक वेदन्नयतो बालं सम्भट्टमपि चैव जत् इज्जते वरदर्शश्च तं जन्तुं विद्धिराजसं विधिहीनमधिष्ठानं मन्त्रहीनं मदक्षिणं श्रद्धाविरहितं जगं तं संपरिचक्षते तमद्देज गुरुप्रत्वं पूजनं शौचं आर्जवं ब्रह्मचर्यामहिंसा च स्वर्णं तपयोच्यते अनुद्वेगकरं अवाक्तं सत्यं प्रियहितं च यत् श्रद्धया वचनं चैव वाङ्मयं तपच्यते मनोपसादसम्मत्तं मौनमात्मविनिग्रहं भावसंसतिरित्येतत् तपमानसमुच्यते श्रद्धया तपस्तत्विदं नरै अवलकांक्षे विरजक्तै सत्यगमे परिचक्षते तत्कारोमनुजात्वं तपोजं मनोधैव यत् यते तन्यवृत्तं राजसं परमध्रुवं विरयरत्नरोजं विरयाग्रते तपं परस्वत्सदनर्थं वा तत्तामसं उदारीतं तदभमिति दत्तानं दीयते अनुपकारिणे दशकाले च मत्ते च तत्तानं सत्यकं स्मृतं दत्तब्रह्मोपकारक्तं फलमुद्दशी पापोनं येरियो परिक्लिष्टं तत्तानं रजसंस्मृतं परिसकाले दत्तानं उपज्जन्वश्च धीयते सत्कृतम् अवक्तातं तत्तामसम् उदारितम् अहं तत्सदिति निर्देश ब्रह्मणः त्रिविधस्मृत ब्रह्मणस्तेन भेदश्च यज्ञश्च भेदापुरां तस्मादुदारितं तदुदानो तव क्रिया प्रवर्तन्ते विधानोक्तं सततं ब्रह्मोपाधिनं तदित्तानभिसन्धाय फलं जग्गतव क्रिया धनक्रियाश्च विविधा। क्रियन्ते मोक्षकाङ्क्षेभिः सद्वासे सद्भावे च सदित्ते तद्व्रजच्छते प्रशस्ते कर्मणि तथा तस्तब्ध भट्टविभ्योरे गर्भेण च स्थिते सदिचच्चते कर्म चैव तदत्तेय सदित्ते भस्तियादि वस्त्रताहुतं दत्तं तपस्तत्तं कृतं जयत् प्रसदित्तं श्रीवरदा नौ च तत्प्रत्तमयीह ब्रह्मर्वानग ब्रह्माहमे ब्रह्मर्णौ।